नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। केरळराज्ये कांग्रेस् दले मुख्यमंत्री पदार्थं सञ्जाते मत्सरे महान् आघातः कांग्रेस् दलं प्रति जायते स्म। अस्य पश्चात्तरे एव पूर्वविपक्षनेता श्री वी.डी. सतीशन् महोदयः मुख्यमंत्री पदम् आरूढवान् अस्ति। के.पी.सी.सी. अध्यक्षः श्री सन्नी जोसफ, प्रवर्तक अध्यक्षौ श्री ए.पी. अनिलकुमार, श्री पी.सी. विष्णुनाथ प्रभृतयः मन्त्रिपदेषु आगताश्च। अधुना येषां पदानां लब्ध्यर्थं बहवः कांग्रेस् दलनेतारः मत्सरबुद्धिं प्रकटयित्वा रङ्गे समागताः सन्ति। कोडिकुन्निल सुरेश एम.पी., बन्नी बहनान एम.पी., के.सी. जोसफ, मात्यु कुळनाडन एम.एल.ए. प्रभृतीनां नामानि एतेषु स्थानेषु श्रूयन्ते। अस्मिन् विषये कांग्रेस् उन्नताधिकारी संघस्य ताल्पर्यानुसरणमेव कार्यक्रमाः सम्भवेयुः। भारतराष्ट्रस्य बृहत् नौनिर्माण संघः कोच्चिन् शिपयार्ड गुजरात राज्ये अपि प्रसारयितुं पद्धतिः आविष्करोति। गुजरात राज्ये काढिनार देशे नौकानां स्थितीकरणार्थं 70,500 कोटी रूप्यकाणां पद्धत्याः आविष्करणार्थं प्रधानमंत्री श्री नरेंद्र मोदी महोदयः अनुमतिम् अदात्। यदि प्राबल्ये भवेत् तर्हि महानौकानां स्थितीकरणार्थम् इतरराष्ट्राणां साहाय्यं न स्वीकर्तव्यम्। सार्वजनीनस्थापनयोः कोच्चिन् शिपयार्ड दीनदयाल पोर्ट संघौ च अस्याः पद्धत्याः पश्चात् वर्तेते। धन्यवादः।